कमलेश मिश्री श्री प्रभात रंजन महाभागवत बहु अहम प्रशंसित तत्र भवद्भि भ्रमो न कार्य नाहम तादृशा एतेषां सुप्तौ रजत भ्रमो जातः जड़ोस्मि नम काचित प्रज्ञा भ्रांताय में खलु वदन्ति अस्तु। भगवत कृपया श्री विश्वनाथ कृपया श्री जगन्नाथ कृपया जब किंचित लब्धम विद्या लेसु मया लब्ध तत्पुरस्सरम किंचित वक्तुमहं प्रभवामि। अयम ग्रंथः श्री कमलेश मिश्र महाभागैः लिखितः संपादितश्च दृष्टचरो अयम ग्रंथः अद्वैत वेदांते सिद्ध पदार्थः इति सर्वेषु दर्शनेषु दर्शनीयतमं दर्शनं वेदांत शास्त्रं तत्रापि द्वैताद्वैत विशिष्टाद्वैत शुद्धाद्वैताद्वैतेषु नानाविधेषु मार्गेषु दर्शनीयतमं उत्कृष्टतमं च अद्वैत दर्शनम् इति मन्ये। अस्मिन् ग्रंथे के पदार्थाः एभिः लिखिताः इति तैरेव प्रतिपादिताः किंतु संक्षेपेण अहम वच्मि एतद् ग्रंथस्य वैशिष्ट्यम्। प्रायः पट्टनायक महाभागेन लिखिता प्रबंधा मया दृष्टा चित्रेण सह वेदांत शास्त्रं प्रकटयन्ति प्रलयकुमार महाभागेन एतैः सर्वमहाभागैः लिखितं सुधाकरंजन महाभागेन लिखितं तद् मया सर्वं दृष्टं सर्वमेव प्रशस्ततमं लेखनं किंतु इदानीं प्रकृतम् अस्ति अद्वैत वेदान्ते सिद्ध पदार्था। अद्वैत वेदान्तं नाम द्वाभ्यां प्रकाराभ्यां इतं द्वितं द्वितमेव द्वैतं न विद्यते द्वैतं यत्र तत् अद्वैतं। द्वैतं नाम भेदः भेदस्यैव द्वाभ्यां प्रकाराभ्यां अनुयोगी प्रतियोगिभ्यां निरूपणं क्रियते सादृश्यं वा स्यात् सादृश्यस्यापि अनुयोगी प्रतियोगिभ्यां निरूपणं भवति किन्तु सादृश्यमपि भेद घटितं भवतीति कृत्वा भेद एव द्वैतपदेन गृह्यते न विद्यते द्वैतं भेदो यत्र भेदाश्च सजाति विजाति सबद भेदा भवन्ति यत्र ब्रह्मणि न सजातीयो भेद न वा विजातीयो भेद न वा कश्चित् स्वगतो भेद निरवयवत्वा तद् अद्वैतं ब्रह्मैव तस्य ब्रह्मण स्वरूपलक्षणं ततः लक्षणं च अस्मिन् ग्रन्थे लेखकेन लिखितं सच्चिदानंद रूपं स्वरूपलक्षणं यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ते संविशन्ति इत्यादि ततस्थ लक्षणं च उभय लक्षणं लिखितं। पदार्थानां विभागे यद्यपि अद्वैत वेदांत अद्वैत वेदांते एकमेव तत्त्वं परब्रह्म इतरत् सर्वं नास्ति इति न वदामः किन्तु अनुभूयन्ते व्यवह्रियन्ते च ते सदा सद्भ्यां विलक्षणाः अनिर्वचनीयाः पदार्थाः सन्ति व्यवहारिका वा प्रातिभासिका वा किन्तु त्रिकालाबाध्यत्वं नाम पदार्थत्वं वा तत्त्वं वा इति अङ्गीक्रियते त्रिकालाबाध्यम् एकमेव परब्रह्म सदैव सौम्य इदमग्रयासी एकमेवा द्वितीयमिति श्रुते अतः एकमेव पदार्थो वा भवतु यद्यपि पदस्य अर्थः पदार्थः केन पदेन अभ्यर्थ्यते अभिधीयते न केनापि पदेन ब्रह्मा अभिधातुं शक्यते तर्हि पदार्थ इति कथम्
केन पदेन ब्रह्म विधातुं शक्यते, ब्रह्मण शक्तेर अभावा अविधेयं ब्रह्म नास्ति, शब्द प्रतिपाद्यम कथम भवेत, आगम शास्त्र से तस्मिन् ब्रह्मणि प्रामाण्यम कथम उपपद्येत इति कृत्वा कथंचित शाखा चंद्र न्यायेन रुंधति दर्शन न्यायेन लक्षणावृत्तया वा तात्पर्यवृत्तया वा शब्देन वैदिकेन शब्देन ब्रह्म लक्ष्यते तत्त्वमस्यादि पदेन। अतः पदार्थ इति वक्तुं शक्यते, पदाभिगम्य पदलक्षण दिया है। एवं तावद्भवद्भि अवगन्तव्यम्, सर्वे एव शब्दा घटपटादि शब्दा घटपटाद्यर्थवाचिका सन्ति, किंतु घटपटादीनां सर्वेषां परब्रह्मण चैतन्ये शुद्धे अध्यस्तत्वात् न चैतन्यं विहाय ते सत्तां लभन्ते। अतः घटपदेन घटावच्छिन्न चैतन्यं वाच्यं, पट शब्देन पटावच्छिन्नं चैतन्यं वाच्यं एवं आयाति निष्कर्षः। जब सर्वे शब्दा उपहित ब्रह्म वाचका, सर्वे वो शब्दा शुद्ध बुद्ध मुक्त स्वरूप ब्रह्म लक्षका इति, यतः तत्त्वमस्यादि वाक्येन तत्पदं सर्वज्ञत्वाद् विशिष्ट चैतन्य वाचकम्, त्वं पदं च अल्पज्ञत्वाद् विशिष्ट चैतन्य वाचकम्, लक्ष्यं तु केवलं शुद्धं एकमेव इति। अतः यथा रामानुज वेदान्ते सर्वे शब्दा ब्रह्माभिधायका चिरचित विशिष्ट ब्रह्माभिधायका, तथा यहापि अद्वैत वेदान्ते वक्तुं शक्यते सर्वे शब्दा घटपटादि उपहित चैतन्यवाचका, किंतु तत्र लक्षणानांगी क्रियते, इह तु लक्षणांगी क्रियते, किंतु सर्वै शब्दैः ब्रह्मैव शुद्धं लक्ष्यम्, अतः एकमेव तत्त्वम्। यश्चासौ घटात् पटो भिन्नः पटात् घटो भिन्नः इति विविधा भेदा भास्यन्ते अनुभूयन्ते व्यवह्रियन्ते च, नहि भेदम् अनङ्गीकृत कश्चित् व्यवहर्तुं शक्यते केनचित् व्यवहर्तुं शक्यते, तस्मात् भेदोऽपि अङ्गीकार्यः सच भेदः अनुभूयमानः प्रत्यहं व्यवह्रियमानः, सत्यो वा मिथ्या वा ग्रंथकारेण उक्तं ते भेदा व्यवहारिका न पारमार्थिका, पारमार्थिकत्वं नाम त्रिकालाबाध्यत्वं, त्रिकालाबाध्यास्ते भेदा न भवन्ति, अनुयोगी प्रतियोगी भ्याम निरूपिता भेदाः ते परमार्थभूता न सन्ति। कुतः न सन्ति? अनुयोगी प्रतियोगी भ्याम भेदः, भेदस्य खण्डनं खण्डन ग्रंथे चित सखी ग्रंथे अद्वैत ग्रंथे च बहुधा कृतः, इह न विस्तारयामः, संक्षेपेण एव वदामि। सिद्धान्तः न भेदः पारमार्थिकः, भेदस्य पारमार्थिकत्वेन निरूपयितुं अशक्यत्वात्। कुत इति चेत् अयं घटात् पटो भिन्नः इति योऽयं भेदः स प्रत्यक्षेण गृह्यते चेत् वर्तमानकालिकस्यैव प्रत्यक्षग्राह्यत्वं, न तु अतीतकालिकस्य वा भविष्यत्कालिकस्य इति, तर्हि प्रत्यक्षेण सर्वदा त्रिकालाबाध्यत्वं भेदस्य कथं गृहीतुं पार्यते? न च अनुमानेन न वा आगमेन, भवेन्नाम आगमेन अनुमानेन प्रत्यक्षेण वा कश्चित् भेदः प्रतिपाद्यः, स तु पारमार्थिक एव इति न वक्तुं शक्यते, भेदस्तु प्रतिपाद्यते। अतः कयाचिदपि युक्त्या अपरापि सन्ति बह्व्यः युक्तयः, भेदो हि कीदृशः अनन्याभावरूपो वा धर्मरूपो वा स्वरूपं वा इति अन्यद् वा इति चतुर्षु पक्षेषु चतुरः पक्षान् आदाय शास्त्रकारैः सर्वे पक्षाः तत्र खण्डिताः। अतः संक्षेपेण अवगन्तव्यं भेदः न पारमार्थिकः, पारमार्थिकं ब्रह्म इति। इमे विषयाः अत्र
अद्वैत वेदांत सिद्ध पदार्थानां यदि सिद्ध पदार्थ इति संकितं पदार्थ इति बहुवचनं प्रायः एकस्यैव वस्तुतः पदार्थत्वम् अंगीक्रियते पदार्थ इति कथम् एवम् अवगन्तव्यम् एकमेव ब्रह्म यद्यपि अस्ति तथापि व्यवहारेण व्यवहाररूपे बहवः पदार्थाः सन्ति किन्न पश्यसि संसारं तत्रैव ज्ञानफलकृतम् अनन्तकोटिब्रह्माण्डरूप संसारं तत्रैव ब्रह्मणि कल्पितम् अतः किमाश्चर्यम् अस्मिन् अद्वैते ब्रह्मणि विविधानां भेदानां व्यवहारिकत्वे अतः व्यवहारिकपक्षमादाय पदार्थवादि तैः विद्वद्भिः साक्षिसिद्धा पदार्थाः मानसिद्धा पदार्थाः स्वतः सिद्धा पदार्थ स्वतः सिद्धत्वं नाम प्रमाणानुपेक्षत्वं स्वतः सिद्धत्वं केनचित् प्रमाणेन न प्रमातुं शक्यते ब्रह्म तच्च स्वप्रकाशम् अभिधेयत्वे सति अभिधेयत्वे सति व्यवहारयोग्यत्वं वा अपराधीन प्रकाशत्वं वा संविद रूपत्वं वा स्वप्रकाशत्वं ब्रह्मण अंगीकृतम् तत्र ब्रह्मणि न प्रत्यक्षं नानुमानं न च आगमः किम् आगम प्रमाणेनापि अगम्यं ब्रह्म यदि चेत् तर्हि आगमः व्यर्था एव भवेयुः किमर्थं शास्त्रे श्रमः क्रियेत तर्हि उच्यते शास्त्रगम्यमेव ब्रह्मतत्त्वम् शास्त्रजन्या शास्त्रं नाम वेदादिशास्त्रं तत्रापि शास्त्रं महावाक्यं तत्र तत्त्वमस्यादि अहं ब्रह्मास्मि प्रज्ञानं ब्रह्म अयमात्मा ब्रह्म इत्यादिभिः महावाक्यै जावृत्तिः जायते श्रवण महावाक्य श्रवण मनन निधिध्यासनेभ्यः जा अखण्डाकारा वृत्तिर्जायते अहं ब्रह्मास्मि इति रूपा तया वृत्तिया ब्रह्म विषयी क्रियते न यदि विषय विषयी क्रियते तर्हि मान सिद्धं ब्रह्म यदि न विषयी क्रियते तदा न मान सिद्धं तर्हि तत्र प्रमाणं किम् एवम् अवगन्तव्यं स्वतः प्रमाणं वस्तु ब्रह्म उच्यते तच्च ब्रह्म वृत्त्या व्याप्यं न वा अखंडाकार वृत्ति विषय भूतं भवति वा न भवति वा इति अस्ति विवादः आचार्याणां तत्र विवरणाचार्याः वदन्ति शुद्धं ब्रह्मैव अखंडाकार वृत्ति विषयो भवति किन्तु भामतिकारः वदन्ति शुद्धं तु न वृत्तिव्याप्यम् इति कुत इति चेत् एवं सूक्ष्मेण अवगन्तव्यं भवद्भिः वृत्ति संसारं विनाश्य केवलं अहं ब्रह्मास्मि इत्याकाराकारिता वृत्ति अवतिष्ठते ब्रह्म विषयीकृति यदि शुद्धं ब्रह्मवृत्ति व्याप्यं स्यात् तर्हि वृत्ति तु अस्त्येव अतः वृत्तिविशिष्टमेव वृत्ति उपहितमेव चैतन्यं ब्रह्म तत्रापि तस्मिन् काले अपि भवति इति कदापि वृत्तिकाले शुद्धं ब्रह्म न जायते यावत् कालं वृत्ति अवतिष्ठते तावत् कालं ब्रह्म शुद्धम् इति वक्तुं कथं शक्यते तस्मात् भ्रान्तिकाराणां मते वृत्तिकाले वृत्तुपहितं ब्रह्मयो विषयीभूतं ब्रह्म तर्हि शुद्धं ब्रह्म आगमस्य शास्त्रस्य विषयो न भवति न भवति तर्हि कथम् आचार्येण शङ्कराचार्येण उच्यते नायमेकान्तेना विषयः अहं प्रत्ययगोचरत्वात् तत्र भ्रान्तिकाराः वदन्ति तद् उपहित ब्रह्मविषयकं वाक्यं भगवत्पादानं उपहितं वृत्तुपहितं ब्रह्म वृत्तिविषयो भवति भवतु किन्तु शुद्धं तु न कस्यापि वृत्तिविषये अतः केनापि शब्देन शुद्धं ब्रह्म नाभिधातुं शक्यते कथञ्चित् लक्षण या भवतु भवतु वा किन्तु विवरणाचार्याः वदन्ति एतदेव भाष्यम् आधारीकृत्य नायमेकान्तेनाविषयः अपि तु अहं प्रत्ययस्य गोचरो भवति अस्मत्प्रत्ययविषयत्वात्
ई शुद्धम ब्रह्मापि वृत्ति विषयो भवति इति भाष्यकार। अन्यथा शास्त्र व्यर्थक प्रसंगस्य अतः शास्त्र जन्या खंडाकार निरंध्र मणि मयु खवत निरंतरा जा अखंडाकार वृत्ति तैल धारावत निरंतरा संस्कार दीर्घ काल निरंतर सत्कार सेविता दृढ़ा जा वृत्ति तया वृत्तिया शुद्धम ब्रह्म विषय कृहि। तरी वृत्ति व्याप्यत्वम ब्रह्म स्वप्रकाशत्वम स्यात् सिद्धांत अद्वैत सिद्धि कारा वदन्ति वैमत्यमनयो आचार्यो आकलय्य सिद्धांतम सिद्धांत निर्णयम करोति। एकाचार्य वदति अद्वैताचार्य वृत्ति विषय भवति एकस्य वदति न भवति इति किमस्माभिः कर्तव्यम् शिष्यैः तर्हि तेन उच्यते शब्दजन्या वृत्ति विषयत्वम् इत्यर्थः। शब्द ब्रह्म वृत्ति विषयो न भवति वृत्ति विषयो भवति प्रत्यक्षा प्रत्यक्षानुमान उपमान प्रमाण जन्या जागृति तस्य अविषय ब्रह्म किंतु तत्त्वमस्यादि वाक्येन जा खंडाकार वृत्तिर्जायते शब्द जन्या जागृति तद विषयत्वं ब्रह्मणि न निवार्यते इति उभयोः आचार्ययोः ऐकमत्यं तत्र अद्वैत सिद्धिग्रन्थे प्रतिपादितम् अस्तु। एवं पदार्था अत्र विचारिता साक्षी सीधा कोयम साक्षी नाम स्मर्यते खलु पाणिनीयम सूत्रम साक्षाद्रष्टर संज्ञा यानी साक्षाद्रष्टा ज स साक्षी साक्षाद्रष्टा को द्रष्टर साक्षात्वम नाम वृत्तिमनपेक्ष इंद्रियाणपेक्ष पश्यति स साक्षाद्रष्टा। को असौ साक्षी अत्र किम जीव साक्षी ईश्वरो वा साक्षी ब्रह्म परमेश्वरम वा साक्षी शुद्धम उपहितम वा साक्षी इति प्रश्न। जावता जावत अज्ञानादि उपाधि अज्ञानम अज्ञान जन्यश्च प्रपंच जावत उपाधि भवति तदापि उपहितम ब्रह्म भवति यदा च विशेषणम भवति तदा विशिष्टम ब्रह्म जायते यदा तो उपलक्षणम भवति तदा तद उपलक्षितम ब्रह्म जायते एवं अवगंतव्यम अज्ञानम एकम विदेते तेन विशिष्टम यत् चैतन्यम तद अज्ञान विशिष्टम चैतन्यम ईश्वर इति उच्यते तदेव अज्ञानम यदा उपाधि रूपेण ज्ञायते तरी अज्ञान उपहितम चैतन्यम साक्षी इति उच्यते तद अनुपहितम यत् चैतन्यम तत्तुरीयम चैतन्यम इति उच्यते तेष्वेव अज्ञानादि प्रपंचेषु नियमयत् अंतर्यमयत् च ब्रह्म अंतर्यामी इति उच्यते। अतः साक्षी क इति अवगंतव्यं यथा जीवस्य स्वरूपं वेदान्ते अंतःकरणावच्छिन्न चैतन्यं जीव अवच्छेदच्च विशेषणेनापि भवति उपलक्षणेनापि भवति उपाधिना भवति कोयम भेद उपलक्षण उपाधि विशेषणान इतर व्यावर्तकर्ते सति विद्यमानत्वे सति विधेयान्वयित्वं विशेषणत्वं यत् खलु इतर व्यावर्तकं भवति विधेये च क्रियादौ अन्वेति अस्ति च तद्विशेषणं भवति यथा नीलं घटमाने इत्यादौ उपलक्षणं च अविद्यमानत्वे सति इतर व्यावर्तकत्वं विधेया अनन्वयित्वं यथा काकवंतो देवदत्तस्य गृहः गृहेषु देवदत्त गृहेषु काकः नास्ति इदानीं पुरा आसीत् कदाचित् तस्य किञ्चित् उपलक्ष्यतावच्छेदकं पुत्रणत्वादि विद्यते तदेव दृष्ट्वा कश्चित् ब्रवीति काकवंतो देवदत्तस्य गृहः वाराणस्यां नाटी इमली इति उच्यते मुहल्ला नामक नाटी इमली नास्ति यदा आसीत् तदा विशेषणम्
इदानीं नास्ति तदा तदेव उपलक्षणं जातं। बांस फाटक इति उच्यते, यदा बांस फाटकः आसीत् तदा विशेषणं, इदानीं तदेव उपलक्षणं जातं। अविद्यमानत्वे सति इतर व्यावर्तकत्वे सति विधेया अनन्वित्वे सति उपलक्षणं उच्यते। कश्चास उपाधिः, उपाधिर्नाम विद्यमानत्वे सति विधेया अन्वयित्वे सति इतर व्यावर्तकम् व्यावर्तकः उपाधिर्भवति। यथा कर्णसस्कुल्यवच्छिन्नं नभः श्रोत्रम्, श्रोत्रमेव नभः, यतः समवायसम्बन्धेन शब्दस्तत्र श्रूयते उत्पद्यते च। किन्तु यदि केवलं नभः श्रोत्रम् इति उच्येत तर्हि कर्ण एव न परिचीयत कुत्र अस्ति मम कर्ण इति, अतः उपाधिर्तत्र दीयते कर्णसस्कुल्यवच्छिन्नम्। अत एव मम गन्तव्यं कः साक्षी, कः ईश्वरः, कः जीवः, अन्तःकरण चैतन्य विशिष्टं चैतन्यं जीवः, अन्तःकरण उपहितं चैतन्यं जीव साक्षी इति, अन्तःकरणानुपहितं चैतन्यं शुद्धं, तस्मिन्नेव अन्तःकरणे प्रतिबिम्बितं वा तदवच्छिन्नं वा चैतन्यं जीव इति उक्तम्। यदा उपाधि व्यतिरेकेण चैतन्य उपरि दृष्टि दीयते तदा तदेव साक्षी अंतर्यामी इत्युच्यते। एवम् एकस्मिन्नेव अंतःकरणे एकधा द्विधा त्रिधा चतुर्धा चैतन्य सत्प्रदेशो जायते, तर्हि एकस्मिन्नेव चैतन्ये एकेनैव अंतःकरणेन उपाधिभेदात् उपलक्षणभेदात् निमित्तभेदात् च साक्षी इत्युच्यते। जीव साक्षी, जीवांतर्यामी जीवः इति भेदाः बहवः सन्ति। के साक्षिभाषिणः? वृत्तिं विना सुखदुःखादयः वृत्तयः अन्तःकरणम् इमे पदार्थाः साक्षिणः साक्षादेव भाष्यन्ते। तत्र वृत्तिः अपेक्षते इति एके सामाचार्याणां मतं, वृत्तिर्नापेक्षते इति अन्य सामाचार्याणां मतं। ये प्रातिभाषिकाः पदार्थाः भवन्ति सुप्तिरजतादिकं स्वप्नादिकं, तदपि साक्षिभाष्यम् एव, तमः पदार्थोऽपि साक्षिभाष्य, साक्षिण्येव अध्यस्ता ये पदार्थाः सन्ति ते साक्षिभाष्या। अतः केचन साक्षिभाष्याः अथवा एवं विभागः क्रियतां, पारमार्थिकाः, व्यवहारिकाः, प्रातिभाषिकाः। व्यवहारिकाः अपि साक्षिसिद्धाः भवन्ति, केचन मानसिद्धाः भवन्ति, प्रातिभाषिकाः तु साक्षिसिद्धाः एव भवन्ति। मान सिद्धा पदार्थ इत्यस्य अर्थ यथा घटं पश्यामि तत्र घटचक्षुषोर् सन्निकर्षे जायमाने सति अन्तःकरणस्य वृत्ति काचिद् बहिर्निर्गत्य घटाकाराकारा जाय काराकारिका जायते। तत्र घटावच्छिन्न चैतन्यस्य घटाकारावच्छिन्न चैतन्यस्य च ऐक्यं भवति, तस्मात् तेन घटाद्यवच्छिन्न चैतन्येन स्फुरितेन प्रकाशितेन अनाधृतेन घटः प्रकाश्यते। घटस्य प्रकाशकः विषयावच्छिन्न चैतन्यमेव। वृत्ति तु तत्र आवरणनिराकरणं, वृत्त्यावरणनिराकरणं क्रियते। इमे घटादयः शब्दा मानसिद्धा इति उच्यन्ते। किं नाम व्यवहारिकत्वं, किञ्च प्रातिभाषिकत्वं, किञ्च पारमार्थिकत्वं, पारमार्थिकत्वम् उक्तं त्रिकालाबाध्यत्वं। कश्चासु व्यवहारिकः पदार्थ, व्यवहारे ये उपलभ्यन्ते ते व्यवहारिका। ब्रह्मापि अहं ब्रह्मास्मि इत्याकाराकारी वृत्त्याख्ये व्यापारे उपलभ्यते, अतः तत्रापि व्यवहारिकत्वं प्रसज्येत। इत्येतदर्थं व्यवहारिकस्य किञ्चित् लक्षणम् अवश्यं कर्तव्यं। किं ब्रह्मप्रमातृक्ताबाध्यत्वे सति चिद्भिन्नत्व सति प्रतीत्य अर्हत्वं व्यवहारिक। ब्रह्मप्रमातृक्ताबाध्यत्वम् इति उच्यतां ब्रह्मप्रमया यस्य, ब्रह्मप्रमातृक्तया प्रमया यस्य घटादेह पदार्थस्य बाधो न भवति सो असौ व्यवहारिक। उत्तरज्ञानकालेन उत्तरज्ञानमात्रेण बाध्यत्वं वा
प्रतिभास काले प्रतिभास्यमानत्वं वा उपलब्धत्वं वा प्रातिभासिकत्वं इति त्रिविधानां पदार्थानां वैशिष्ट्यं विभाग अत्र वेदांत शास्त्रे कथितम्। अलमिदानीं एतद् ग्रन्थस्य बहु उपयोगी अयं ग्रन्थः भवति पाठनीयः अवलोक्याहं वयं प्रमोदामहे धन्यवादं च धन्यवाद राशिं च तस्मै श्री कमलेशमिश्रामि प्रभात रंजन महाभागेभ्यश्च धन्यवाद राशिं वितरामि यैः अहम् अत्र आकारितः एतादृशं सौभाग्यं च लब्धम्। इमे अध्यक्षपादाः सभापति महोदयः यद्यपि अहं विशेषतः एनां न जानामि किन्तु अद्यैव व्यवहारेण वचनेन वाक्पटुतया च जानामि इमे पुरुषः बहुशः प्रणम्याः सन्ति। इदमिदानीं भामतिग्रन्थः अध्यासभामतिग्रन्थः मया अत्र पाठनीयो भविष्यति इति तैः आवेदितम्। अध्यास भाष्यम अध्यास भामति वाचस्पति मिश्राणां भामति ग्रंथ अति प्रशस्ततम ग्रंथ। यद्यपि सर्वतंत्र स्वतंत्रा इमे है वाचस्पति मिश्रा महामहान भावा तेषां उक्तौ कस्य बुद्धि कसरे तथापि अल्पज्ञोऽहं कथंचित तेषामेव मिश्राणां वाचस्पति मिश्राणां कृपया किंचित किंचित अवबुद्धि अहम वदिष्यामि यथा कालं यथा प्राप्त कालं। तत्र भगवत्पादानां ब्रह्मसूत्रेषु शारीरिक मीमांसा सूत्रेषु भगवत्पादानां यत् शारीरिक मीमांसा भाष्यं तद् अतीव प्रसिद्धं प्रसन्नं गंभीरं च सर्वेषु भाष्येषु प्रशस्ततमम्। अनंतर्वर्तिनः ये भाष्यकारा तदर्थमेव आकृष्य वा अवलंब्य वा स्वस्वभाष्याणि चक्रु भाष्याणि चक्रु। तत्र भामतिकारा वाचस्पति मिश्राणां भामति नामनी टीका अस्ति अतीव प्रशस्ता प्रांजल भाषया लिखिता यद्यपि तत्रापि भामती काराणां चरण कमलेषु अतीव श्रद्धावनता वेदांत कल्प तरु कारा वेदांत कल्प तरु नामिका टीका भामती टीका लिखे महान संप्रदाय एते समाचार्य। तत्रापि कल्प तरु माश्रित्य कल्प तरु परमल परिमल नामनी टीका अपय दीक्षित महाभागैः विरचित ते अपय दीक्षिताः महाशया महामहाविद्वांसा आसन। तस्मिन् काले एका उक्ति जाता कस्यचित् विदुषः परीक्षा चेत् परीक्षकाः पृच्छन्ति स्म किं दीक्षित कृतिं जानासि वेत्सि यदि जानासि तर्हि त्वम् उत्तीर्ण यदि न जानासि तर्हि अनुत्तीर्ण इति ते साहित्यिका अपि मीमांसका अपि वैयाकरणा अपि इति महत्पाण्डित्यं कल्पतरुकाराणां महत्पाण्डित्यं। भामति च चतुर्षु सूत्रेषु प्रत्यध्यायं प्रतिपादन च विरचिता यद्यपि पञ्चपादिका टीका अस्ति किन्तु पञ्चपादेषु एव पञ्चपादिका माश्रित विवरणाचार्यै महामहाविद्वांसः आसन् विवरणाचार्य सम्प्रदायविदः तेषां टीका अस्ति किन्तु सम्पूर्णं भाष्यम् अवलम्ब्य भामति टीका प्रशस्ततमा। इमे वाचस्पति मिश्रा नैयायिका अपि योगशास्त्रविदोऽपि सांख्यशास्त्रविदोऽपि मीमांसका अपि वैयाकरणा अपि किं न ते सन्ति किन्तु भामत्यां यथा पाण्डित्यं प्रस्फुटितं तेषां तथा अन्यत्र न इति जानी है। अतः तस्य ग्रंथस्य सावधानतया श्रद्धया च वेदांत शास्त्रमिति कृत्वा अवश्यमेव भवद्भिः श्रोतव्यम्।
अलम बहुभाष्येन पुनः पुनः अहम वच्मि ये भी जब प्रशंसा कृता ताभी प्रशंसा भी अहम अतीव लज्जितोऽस्मि न मे तादृशी प्रज्ञा न मे तादृशं बलम तुलसीदासेन उक्तम हाँ तो सदा खरको असवार हाँ तो सदा खरको असवार तुम्हारो ही नाम गयन चला तुलसीदासेन उक्तम भो भगवान श्री राम अहम तो गर्भारोहणे भी अक्षम किंतु भवताम जन नाम श्री राम नाम जगन्नाथ नाम तदेव इदानीम गजोपरी आरोहणम कृतम अतः भगवान नामना श्री भगवतः जगन्नाथ से एतादृशी महिमा यदि अहमपि प्रशंसितोऽस्मि अतः इत्येव उक्त्वा अहम सर्वान् पुनः पुनः प्रणम्य विरमामि।